श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। इदानीं वाच्यादेः प्रतीयमानार्थस्य विषयः भिन्नरूपः इत्येनं विचारं पश्यामः। क्वचित् वाच्यात् भिन्नविषयः इत्युक्ते अत्र आनन्दवर्धनाचार्यः किं वक्तुमिच्छति, वाच्यप्रतीयमानार्थयोः विषयः भिन्नः इति वक्तुमिच्छति। वाच्यप्रतीयमानयोः भेदमेव दर्शयन्नस्ति खलु, अतः अत्र उच्यते विषयभेदः। वाच्यस्य विषयः अन्यः, प्रतीयमानार्थस्य विषयः अन्यः। तस्य उदाहरणमस्ति, कस्य वा न भवति रोषो दृष्ट्वा प्रियायाः सौरणम् अधरम्, सभ्रमरपद्माघ्राणशीले वारितवामे सहस्व इदानीम्। प्रियायाः सौरणम् अधरं दृष्ट्वा कस्य वा रोषः न भवति। हे वारितवामे, सभ्रमरपद्माघ्राणशीले इदानीं सहस्व। सौरणमधरं, व्रणेन युक्तम् अधरं, वारितवामे। वारितेऽपि नाम निवारितेऽपि प्रतिषिद्धेऽपि वामा नाम प्रतिकूला, तत्सम्बुद्धौ भवति वारितवामे इति सम्बोधना। सभ्रमरपद्माघ्राणशीले, भ्रमरेण सहितं सभ्रमरं। सभ्रमरं यत् पद्मं तत् सभ्रमरपद्मं। तद् आघ्रातुं शीलं यस्याः सा, तत्सम्बुद्धौ सभ्रमरपद्माघ्राणशीले इति भवति। इदानीं सहस्व। काचित् अविनीता नायिका कुतश्चित् उपनायकात् खण्डिताधरा नायकस्य गृहमायाति। ताम् अवलोक्य तस्याः पतिः न क्रुध्येत् इति धिया नायिकायाः काचित् विदग्धा सखी तद् भर्तुः सन्निधानेऽपि तम् अनवलोकमाना इव तद्वाच्यतां परिवर्तुम् एवम् आह। लोके यः ईर्ष्यालुः नास्ति, सः अपि भर्ता प्रियायाः अकारणमपि सौरणम् अधरम् अवलोक्य कुतश्चिद् हेतुं सम्भाव्य क्रुध्यत्येव। मुहुर्मुहुः मया त्वं निवारिता, परन्तु मदीयाम् आज्ञाम् अस्वीकृत्य भ्रमरयुक्तस्य पद्मस्य आघ्राणे तत्परे इदानीं कृतस्य स्वस्य औद्धत्यस्य प्रतिषिद्धकर्मणि प्रवर्तनस्य दुःखं यदस्ति तदिदानीं सहस्व। मम वचनं यदि शृणोति तर्हि एवं न भवति, किन्तु मम वचनं न श्रुतं त्वया। इदानीं भवत्याः कृत्यस्य परिणामः यः अस्ति तत् सहस्व। अत्र अस्य पद्यस्य वाच्यार्थः एक एव, परन्तु व्यङ्ग्यार्थः विभिन्नरूपेण व्यवस्थितः। इयम् उक्तिः नायिकायाः सख्याः वर्तते। इयं नायिका निरपराधा इति साधयितुं सा प्रयतते, सखी। व्यङ्ग्यार्थविषयाः अत्र विभिन्नाः सन्ति। नायिकायाः सखी तद्भर्तारं प्रति निवेदयितुं वाञ्छति, एषा अनपराधा, अन्यथा विज्ञाय मा भवान् रोषं कुरुताम् इति एकः व्यङ्ग्यार्थः।
शङ्कितान् प्रतिवेशिनः प्रति वक्तुमिच्छति एवं यदस्याः पतिः अमुम् उपालम्भेत क्रुध्येद् वा तदपि भवद्भिः अस्याः अविनयः न ज्ञेयः। एषा अपराधं कृतवती इति भावना न करणीया भवद्भिः इति प्रतिवेशिनां प्रति तस्याः व्यङ्ग्यार्थः। नायिकायाः अविनयेन सम्भावित उपालम्भेन च प्रसन्नां सपत्नीं प्रति निवेदयितुं कामयते। यतोहि सपत्नी तु एवं प्रतीक्षते यत् पतिः आगत्य एनां भर्त्सयेत्, तेन मम सन्तोषः जायते एवं रीत्या। अतः तां प्रति सखी एवं वक्तुमिच्छति यत् इयं नायिका सौभाग्यशालिनी इति। प्रिया इति प्रयोगः अस्ति खलु, प्रियायाः सौवर्णमधरम् इति प्रिया इति अस्ति, अतः प्रिया इति प्रयोगेण तथा व्यज्यते। अत्र सपत्न्याः सन्तोषस्य किमपि कारणं नास्ति, एषा तु प्रिया वर्तते तस्य, अतः भर्त्सनं न करोति इति सपत्नीं प्रति वक्तुमिच्छति इति तृतीयः व्यङ्ग्यार्थः। स्वयं च कृतोपभोगां नायिकां प्रत्येव सा सखी निवेदयति। यां रक्षितुं प्रवृत्ता तां नायिकां प्रत्येव। त्वया एवं न ज्ञेयं यत् एतासां समक्षं खलीकृतास्मि, अपि तु तासां मध्ये सहस्व इति पदेन सौभाग्यप्रख्यापनम् अत्र भवति। अहं कमपि अपराधं कुर्यां, मम सखी मां रक्षति, अतः अहं कथमपि किमपि कर्तुं शक्नोमि एवमित्यादि त्वया न भावयितव्यम् इति नायिकां प्रत्येव व्यङ्ग्यार्थः। चौर्यकामुकं प्रति सखी एवं वक्तुमिच्छति यत् अद्य मम चातुर्येण तव प्रिया मया रक्षिता, पुनः पुनः एवं त्वया तस्याः अधरदंशनं न कर्तव्यम्। यतोहि सदापि रक्षितुं शक्यते इति वक्तुं न शक्यते। अद्य तु कथञ्चित् अहं रक्षितवती तां, तेन पुनः पुनः अस्याः विषये भवता एवं न करणीयम् इति येन तस्याः अधरः व्रणितः जातः तं कामुकं प्रति सख्याः उक्तिः। एष पञ्चमः व्यङ्ग्यार्थः। सहृदयान् प्रति एवं व्यङ्ग्यार्थः ज्ञायते यत् मया चातुर्येण असत्यमुक्त्वा कथम् इयं रक्षिता, तत्यञ्च अरक्षितम् इति प्रशंसनीयं मदीयं चातुर्यम् इति सहृदयान् प्रति व्यङ्ग्यार्थः। यतोहि एतादृशपद्येषु सहृदयाः सख्युः चातुर्यं दृष्ट्वा अवश्यमेव आनन्दमनुभवन्ति इति तत्र तात्पर्यम्। एवम् अत्र वक्त्री एका एव, परन्तु बोद्धारः बहवः, विभिन्नाः प्रतीतयः इति विभिन्नविषयता व्यङ्ग्यार्थस्य इति सिद्ध्यति।